ನವಗ್ರಹ ಸ್ತೋತ್ರವನ್ನು ಪಠಿಸೋಣ ಇದು ವ್ಯಾಸವಿರಚಿತ ನವಗ್ರಹ ಸ್ತೋತ್ರ ದಿನನಿತ್ಯ ಹೇಳಿಕೊಳ್ಳೋದು ಬಹಳ ಉತ್ತಮ ಇವತ್ತು ಶನಿವಾರ ನಾವು ಈ ನವಗ್ರಹ ಸ್ತೋತ್ರವನ್ನು ಪಠಿಸೋಣ ನವಗ್ರಹ ಧ್ಯಾನ ಶ್ಲೋಕ ಎಲ್ಲರಿಗೂ ಗೊತ್ತು ಆದಿತ್ಯಾಯ ಸೋಮಾಯ ಮಂಗಳಾಯ ಬುಧಾಯ ಚ ಗುರು ಶುಕ್ರ ಶನಿಭ್ಯಶ್ಚರ इदं ओं नम सूर्याय चन्द्राय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवेकेतवे नमः इद बहु सुलभवद्यानश्लोक नवग्रहश्लोक ईग्रहस्तोत्र पठसोणकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिम् सर्वपापघ्नम् प्रणतोऽस्मि दिवाकरम् दधि शङ्कतु शाराभम् क्षीरोदार्णवसम्भवम् नमामि शशिनम् सोमम् शम्भोर्मुकुटभूषणम् विद्युत्कान्तिसमप्रभम् कुमारम् शक्तिहस्तञ्च मङ्गलं प्रणमाम्यहम् प्रियङ्गुकलिका श्यामम् रूपेणाप्रतिमम् सौम्यं सौम्यगुणोपेतम् तं बुधम् प्रणमाम्यहम् देवानाञ्च ऋषीणाञ्च गुरुम् काञ्चन सन्निभम् बुद्धिभूतम् त्रिलोकेशम् तम् नमामि बृहस्पतिम् हिमकुन्द मृणालाभम् दैत्यानाम् परमम् गुरुम् सर्वशास्त्रप्रवक्तारम् भार्गवम् प्रणमाम्यहम् नीलाञ्जनसमाभासम् रविपुत्रम्यमाग्रजम् छायामार्तण्डसम्भूतम् तम् नमामि शनैश्चरम् अर्धकायं महावीर्यम् चन्द्रादित्यविमर्दनम् सिंहिका गर्भसम्भूतम् तम् राहुम् प्रणमाम्यहम् फला पुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रम् रौद्रात्मकम् घोरम् तम् केतुम् प्रणमाम्यहम् इति व्यासमुकोद्गीतम् यः व्या पठेत् सुसमाहिताः दिवा बाह्य दिवा रात्रौ विघ्नशान्तिर्भविष्यति नरनारीनृपाणाम् च भवेद्दुःस्वप्ननाशनम् ऐश्वर्यमतुलम् तेषाम् आरोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजाः पीडा तस्कराग्निसमुद्भवाः ः सर्वाः प्रशमम् यान्ति व्यासोर्भूतेर संशयः इति नवग्रहस्तोत्रम् सम्पूर्णम्